एकोनचत्वारिंशत्सर्गः पृथिवी विदारणम्। विश्वामित्रवच श्रुत्वा कथान्ते रघुनन्दनः उवाच परमप्रीतो मुनिं दीप्तमिवानलं श्रोतुमिच्छामि भद्रं ते विस्तरेण कथामिमां पूर्वको मे कथं ब्रह्मन् यज्ञं वै समुपाहरत्। तस्य तद्वचनं श्रुत्वा कौतूहलसमन्वितः विश्वामित्रस्तु काकुत्स्थम् उवाच प्रहसन्निव श्रूयतां विस्तरो राम सगरस्य महात्मनः शङ्करश्वशुरो नाम हिमवानचलोत्तमः। विन्ध्यपर्वतमासाध्य निरीक्षेते परस्परम् तयोर्मध्ये प्रवृत्तोऽभूत् यज्ञः स पुरुषोत्तम। स हि देशो नरव्याघ्र प्रशस्तो यज्ञकर्मणि तस्याश्वचर्यां काकुत्स्थ दृढधन्वा महारथग। अंशुमानकरोत्तात सगरस्य मते स्थितः तस्य पर्वणि तं यज्ञं यजमानस्य वासवः। राक्षसीं तनुमास्थाय यज्ञियाश्वमपाहरत् ह्रियमाणे तु काकुत्स्थ तस्मिन्नश्वे महात्मनः। उपाध्याय गणा सर्वे यजमानमथा ब्रुवन् अयं पर्वणि वेगेन यज्ञियाश्वोपनीयते। हर्तारं जहि काकुत्स्थ हयश्वैवोपनीयतां यज्ञच्छिद्रं भवत्येतत् सर्वेषाम शिवाय नः। तत्तथा क्रियतां राजन् यथा छिद्रक्रतुर्भवेत्। उपाध्याय वच श्रुत्वा तस्मिन् सदसि पार्थिवः षष्टिं पुत्रसहस्राणि वाक्यमेतदुवाचः। गतिं पुत्रा न पश्यामि रक्षसां पुरुषर्षभाः मन्त्रपूतैर्महाभागैः आस्थितो हि महाक्रतुः। तद्गच्छत विचिन्वध्वं पुत्रका भद्रमस्तु वः समुद्रमालिनीं सर्वां पृथिवीमुपगच्छत। एकैकं योजनं पुत्रा विस्तारमपि गच्छत। यावत्तुरगसन्दर्शक तावत्खनतमेदिनीं तं चैव हयहर्तारं मार्गमाणाममाज्ञया। दीक्षितपौत्रसहितः सोपाध्याय गणो ह्यहम् इह स्थास्यामि भद्रं वो यावत्तुरगदर्शनम्। ते सर्वे हृष्टमनसो राजपुत्रा महाबलाः जग्मुर्महीतलं राम पितुर्वचनयन्त्रिताः। गत्वा तु पृथिवीं सर्वाम् अदृष्ट्वाश्वं महाबलाः योजनायाम विस्तारम् एकैको धरणीतलम्। बिबिधु पुरुषव्याघ्र वज्रस्पर्शसमैर्नखैः शूलैरशनिकल्पैश्च हलैश्चापि सुदारुणैः भिद्यमाना वसुमती ननाद रघुनन्दन। नागानां वध्यमानानां असुराणां च राघव राक्षसानां च दुर्दर्शक सत्त्वानां निनदो भवत्। योजनानां सहस्राणि षष्टिं तु रघुनन्दन। बिभिदुर्धरणीं वीराः रसातलमनुत्तमम् एवं पर्वतसंबाधं जम्बूद्वीपं नृपात्मजाः खनन्तो नृपशार्दूल सर्वतः परिचक्रमुः। ततो देवास गन्धर्वाः सासुरा सह पन्नगाः सम्भ्रान्तमनसः सर्वे पितामहमुपागमन्। ते प्रसाद्य महात्मानं विषण्णवदनास्तदा
ऊचु परम संत्रस्ताः पितामहमिदं वचः भगवन् पृथिवी सर्वा खन्यते सगरात्मजैः बहवश्च महात्मानो वध्यन्ते जलचारिणः अयं यज्ञहरोऽस्माकम् अनेनाश्वोपनीयते इति ते सर्वभूतानि हिंसन्ति सगरात्मजाः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे पृथिवीविदारणं नाम एकोनचत्वारिंशः सर्गः।